उवाच दृष्ट्वात्मानं प्रव्यसौमि कदा वैन्यात्पुमान् आत्मा वैताशेष स्वां स्वर्गः प्रजापतिः जगतस्तस्थो सश्चापि व्यथितो धर्मसतां निष्पायते स्वरादेवसो यच्छमीय जीवान् आत्मजे स्वाव्याम्यश्च विरहाद्रोदतीमिव प्रजासु विनस्वेकाः सदा सदा रोगात् तपोवनं तत्राप्यदाध्वनिमो वैखानसुम्यते आरब्धोदप्सि यथा स्वविजये पुरा कन्दमूलफलाहारा शुष्कपर्णासना कुलिता भक्षा कृत्ये कतिचित् पक्षान् वायुभक्षतः ब्रह्म ग्रीष्मे पञ्चतपा वीरो वत्सा स्वासारुषामुनि अकण्ठमग्नाशिशिरे उदके सन्निलेशया तेक्षो यदवागदान्ताउदरेतादिदानन्दितानिला आयुराधीशो कृष्णमचरत्तपय उत्तमम् तेन क्रमासिद्धेन धृतकर्मामराशया प्राणायामे संरुद्ध सर्वरोगच्छिन्नबन्धना शान्तकुमारो।